भारतदेशे अस्माकं बहोः कालात् एकः विशेषः वर्तते यः समताभावः इति कथ्यते। समताभावः वस्तुतः कथं स्यात्? उभयोर्मध्ये एकस्य सौहार्दं भवति तर्हि अन्यस्यापि अन्यस्मिन् सौहार्दं स्यात्। एवम् उभयोः सौहार्दं समानतया भवति तर्हि एव समताभावः सिद्ध्यति। नो चेत् कथं सिद्ध्यति? इदानीम् अस्माकं देशे बहूनि मतानि वर्तन्ते। यानि मतानि अस्माकं भारतदेशसम्बन्धीनि नैव, विदेशीयानि मतानि, इस्लां मतमेकं, क्रैस्तवमतमेकम्, एवं विदेशीयानि मतानि वर्तन्ते। पूर्वकाले अस्माकं पूर्वजाः ते सहृदयाः भवन्ति अस्माकम् उपरि अपि। अतः तेषु सौहार्दं वयं प्रकटयेम इति बुद्ध्या तान् अस्माकं भारतदेशे आहूतवन्तः। किन्तु इदानीं ते किं कुर्वन्ति? इदानीमेव न, पूर्वकालादपि ते किं कुर्वन्तः सन्ति? अस्मान् वञ्चयन्ति, अस्माकम् उपरि कोपं प्रकटयन्ति, अस्माकं विनाशनाय ते सर्वदा प्रयतमानाः भवन्ति। एवञ्चेत् तेषु उपरि अस्माकं सौहार्दं कथं स्यात्? न भवेत्। अपि च व्यासमहर्षिणा भारत इतिहासे एवं कथितमस्ति, यस्मिन् यथा वर्तते यो मनुष्यः तस्मिन् तथा वर्तनीयं स धर्मः इति। यः मनुष्यः यस्मिन् विषये यथा वर्तते सोऽपि तस्मिन् विषये तथैव प्रवर्तयितुम् अर्हः इति। इदानीं ते वञ्चकाः भवन्ति तर्हि वयं सहृदयेन कथं प्रवर्तेमहि? अतः वञ्चनस्य वञ्चनमेव समाधानम्। अतः ये वञ्चकाः ते युक्त्या वा दूरतः परिहरणीयाः इति विज्ञाय समतावादरूपज्वरम् अपसारयन्तु इति अहं प्रार्थयामि।